भूरहसे भूमिरस्य देतिरासे विसध्यायः विश्वस्य भुवनस्य धरतीं पृथिवीं यच्चा पृथिवीन्द्रोः पृथिवीमाहे कुंकेः मानस्तो केतनयमान आयुष्यमान घोषमान अस्वेश्वरिसः मानो विराननुद्रभाविनो बधिर्भविष्यन्ति शतमित्वा हवामहे चित्रं देवानामतकादनीकं चक्षो मित्रस्य वरुणस्य अग्ने अप्राध्याप पृथिवी अन्तरिक्ष सूर्यात्मा जगततुस्स धन्यमहसे धेनो हि देवान् धेनो हि यज्ञम धेनो हि यज्ञमते धेनो हि मां यज्ञन्यम् आदिग्रहं कलशं महित्वा विसन्दिनवः पुनरोजानि वर्तशोषानः ससृकृधारापयस्मते पुनर्माविशदाद्रिः वरुणश्च तन्मनमसे वरुणस्य स्कम्भसर्जनिस्तः वरुणस्य ऋतुसदन्यासि वरुणस्य ऋतुसनमसि वरुणस्य ऋतुसनमासदः गङ्गाद्या सरिता सर्वा समुद्रं ससरांसि च तायन्त यजमानस्य दुरितोऽख्योकारकः ॐ गङ्गे सतमने शैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलस्मिन् सन्निधिं कुरु हिरण्यगर्भः समवर्तताग्रे भूतस्य जातप्रतिरेक आसीत् सदा धारा पृथिवीद्वापते मां कस्मै दिवाय अभिसा विधेम चाखदेक प्रजाता दिव्यभस्त्रिजुगम्पुराः अमेन प्रभुनाभः सुतधामानि सप्त च नमः वर्णाय च वर्णसुताय च उत्कुर्माणाय च विघ्नते च खीदते च प्रखीदते च नमस्कृभ्यस्तनुष्कृभ्यस्य भो नमो वाह किरिकेभ्यः देवानाग्रोधेभ्यः नमः विघ्नक्तिभ्यः विघ्नक्तिनानि हर्तेभ्यः गुरुनाथ विपरापत सुपन्ना पुनरापत विष्णुवे कृणापहि समस्तकृत या फल नदी या फलापस्मया च पुष्पिणी बृहस्पतिस्तस्थान मुञ्चतगमसः गन्धद्वारां धरादष्टां नित्यपृष्टां गणेशं विश्वरिं सर्वभूतानां त्वामि हो भूयश्रियम्मा सिन्धोरिवरबद्धोनेषु घनासु पातप्रपचयन्ति जिह्वाघ्रोतस्य धारष्टीनवाजे कष्टाभिन्दनं हि पुण्यमानं कण्डतकण्डापुरोहन्ति पुरुखापुरुकस्वरे देवानुदुर्वापतेन सहस्रेण शतेन च पतरि गण्डककारि सर्वशत्रुभ्यङ्करे वर्धति नित्य आयुर्पज्ञा शोभलाः ओम भूर्भुवस्सुरसदलक्ष्मीस्वप्न्या होरात्रि पास्मिकेत्राणि रूपस्नो व्याधमिष्ण ईशानमनुमीशान सर्वलोके मयीशानः यज्ञोपवीतं परमः पवित्रं प्रजापतिर्सहजं पुरस्तात् आयुष्मग्रमतिवं च स्वप्नं यज्ञोपवीतं च बलस्तु तेज अलङ्कृणमसि भूय्य अलङ्कृणमे भूयात् नमस्कार कर कलशस्य मुखे रुद्र कंठे विष्णु प्रकृतित अध शैव स्थित ब्रह्मा मध्ये मात्रो गणास्मृत कुख्यो च सागराः सप्त सप्त द्वीपा समेदिनी उदरे सर्वतीर्थानि चिन्तयित्वा प्रपूजयेत् वरुणघटमस्तां श्रीं सुरद्भवः ओम गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निधिनां त्वा निधिपतिं हवामहे वशो मम आहम जानि गर्भद्धमत्वमजासि गर्भधम्म गं गणपतये नमः ओम वरुणस्य स्तम्मनमसि वरुणस्य स्कम्भसर्जनिस्तः वरुणस्य ऋतुसन्यसि वरुणस्य ऋतुसनमसि वरुणस्य ऋतुसनमासदवं वरुणाय नमः ओम आग्रोष्णीन रुसावर्तमानि विष्णुमृतवर्त्यं च हिरण्यन सवितार्थेन देवयाति भुवनानि विष्णुनादित्यद्रवग्रहेभ्यो नमः ओम त्रातारविन्द्र भवितारविन्द्र भवे हवे सुहवं सूरमिन्द्र अयाम शक्रं पुरोहितमिन्द्र शिस्तन भगवात तातं सदिन्द्रास्तिगमाणिभ्यो नमः ओम यदग्राम यदरण्यस्य वायं यदनिरतनुसकृतदवजामहि ग्रामदेवते नमः गणपत्यादिघटाचिदेवताभिमण्डलमाभिमत्रा गच्छत यः गच्छतिश्चत्राधीष्टानं गुरुजापति भुजगनिश्चामि तापतु सुस्थिरोद्भव आवाहन सुस्तापन सुनिध्यान सुनियोतन सकलगुणापकुण्डन धीरमुद्रां विकृत्य महामुद्रा वृङ्गणानि